This call is now being recorded. सर्वेषां हार्दं स्वागतम्। केंद्रीय संस्कृत विश्वविद्यालयः नवदेहली तस्य अनौपचारिक संस्कृत शिक्षण केंद्रं तस्य संस्कृत भाषा दक्षता पाठ्यक्रमस्य वर्गः। अत्र भवतां सर्वेषां हार्दं स्वागतम्। वयम् अधुना दक्षता पाठ्यक्रमे वाक्यव्यवहारः इति प्रथमं पुस्तकं पठामः। वाक्यव्यवहारः क्षम्यतां व्यवहारप्रदीपः इति प्रथमं पुस्तकं पठामः। व्यवहारप्रदीपः पुस्तके प्रथमः स्तबकः तस्य प्रथमः पाठः। प्रथमस्य स्तबकस्य प्रथमः पाठः अजन्त पुल्लिंग शब्दाः इति पाठ्यबिन्दुः इति पाठं वयं पठामः। प्रथमवर्गे वयं केषाञ्चित् अजन्त पुल्लिंग शब्दानां परिचयं प्राप्तवन्तः। अजन्तः इति किं, हलन्तः इति किम्, अच् इति किं, हल् इति किम् इति वयं ज्ञातवन्तः। अच्, हल्, अजन्त, हलन्त इति शब्दानां परिचयं वयं प्राप्तवन्तः। केचन नूतन छात्राः सन्ति, तेषां ज्ञानार्थम् एकवारं सामान्यं पुनरावर्तनं कृत्वा वयम् अग्रे सरामः। संस्कृत भाषायां स्वरः इति शब्दस्य द्वितीयं नाम अच् इति अस्ति। स्वराणाम् अपरं नाम किम् अस्ति? अच्। अच् वदन्ति वा एकवारम्? अच्। सुन्दरम्। स्वराणाम् अपरं नाम द्वितीयं नाम अस्ति अच्। एवम् एव व्यञ्जनानां द्वितीयं नाम किम् अस्ति? हल्। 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 एतत् नाम नूतनम् अस्ति, अतः स्मरणे किञ्चित् ध्यानं रक्षणीयम्। अच्, हल्, अजन्त, हलन्त। अच् अक्षरः, अक्षरं, स्वर वर्णः अन्तिमः अस्ति यस्य शब्दस्य सः अजन्तः शब्दः। अच् अन्ते अस्ति यस्य सः अजन्तः। हल् अन्ते अस्ति यस्य सः हलन्तः। अजन्त तथा हलन्त शब्दाः द्विविधाः शब्दाः सन्ति। राम, बालक, बालिका, महिला, नदी, नदी, कवि, हरि, ऋषि, मुनि, मति, बुद्धि, श्रुति, स्मृति, सवितृ। सविता इति शब्दः मूलरूपेण सवितृ। नेता, नेतृ, माता, मातृ, पिता, पितृ। एते बहवः शब्दाः सन्ति, येषाम् अन्तिमम् अक्षरं स्वरः अस्ति, अच् अस्ति, अ, आ, इ इत्यादि अस्ति। व्यञ्जन अक्षराणि यथा वाक्, वाक् शब्दः अस्ति, ऋत्विक् शब्दः अस्ति, ऋत्विज्, तर्हि तस्य अन्तिमम् अक्षरम् अस्ति ऋत्विज् ज। भिषज इति बहवः शब्दाः अग्रे आगच्छन्ति, वयं यथास्थानं पठिष्यामः। सामान्यरूपेण वयं सर्वनाम शब्दान् पठितवन्तः। एतद्, एतद् इति अन्ते द अस्ति, चिह्नं भवति अन्तिमं द। तत् द मध्ये अकारः नास्ति, अन्तिम अक्षरं द, दकारान्तः। एतद् शब्दः
तद् शब्दः। किम् इति शब्दस्य अन्तिमम् अक्षरमस्ति म। किम् इति शब्दस्य अन्तिमम् अक्षरे म। तर्हि मकारान्तः दकारान्तः एते सर्वे शब्दाः हलन्त शब्दाः सन्ति। हाँ, पुनः एतेषां शब्दानामपि अजन्त शब्दानां हलन्त शब्दानां स्त्रीलिङ्गं पुल्लिङ्गं नपुंसकलिङ्गम् इति भेदाः सन्ति। अजन्त शब्दानां अजन्त पुल्लिङ्गं अजन्त स्त्रीलिङ्गं अजन्त नपुंसकलिङ्गं त्रयः भेदाः। इतोपि हलन्त शब्दानामपि त्रयः भेदाः। अजन्त तथैव हलन्त पुल्लिङ्ग हलन्त स्त्रीलिङ्ग हलन्त नपुंसकलिङ्ग त्रयः अजन्त शब्दस्य भेदा त्रयः हलन्त शब्दानां भेदा। एवं षड् भेदा षोडा विभागः भवति। षोडा इत्युक्ते षट् प्रकारेण शब्दानां विभागः अस्ति। तर्हि प्रथमस्तबके वयं षट् पाठान् पठामः। व्यवहार प्रदीपः पुस्तकम् एतस्य पुस्तकस्य प्रथमः स्तबकः। प्रथमे स्तबके वयं षट् पाठान् पठामः। अस्माकं पाठ्यपुस्तकमस्ति व्यवहार प्रदीपः प्रथमः भागः। तर्हि एतस्य पुस्तकस्य प्रथमस्तबके वयं कति पाठान् पठामः? षड् पाठं पठामः। षट् पाठान् पठामः। तर्हि अत्र प्रथमः स्तबकः प्रथमः पाठः। प्रथमः पाठः अस्ति अजन्त पुल्लिङ्ग शब्दाः। प्रथमः पाठः अजन्त पुल्लिङ्ग शब्दाः। द्वितीयः पाठः भविष्यति तस्य नाम अस्ति अजन्त स्त्रीलिङ्ग शब्दाः। अजन्त स्त्रीलिङ्ग शब्दाः। तृतीयः पाठः अस्ति अजन्त नपुंसकलिङ्ग शब्दाः। चतुर्थः हलन्त पुल्लिङ्ग शब्दाः। पंचमः हलन्त स्त्रीलिङ्ग शब्दाः। षष्ठः हलन्त नपुंसकलिङ्ग शब्दाः। एवं आहत्य कुल मिलाकर षट् पाठाः प्रथमस्तबके सन्ति। द्वितीयस्तबके अपि भिन्न भिन्नाः सप्त पाठाः सन्ति। तेषां विषये अग्रे पठिष्यामः। अधुना प्रथमः पाठः इति पश्यामः। अत्र वयं प्रथमं पाठं पठामः। तत्र प्रारम्भे उपस्थापनवाक्यानि सन्ति। अजन्त शब्दानां परिचयवाक्यानि सन्ति। तेषाम् अभ्यासं वयं कृतवन्तः। अद्य वयं पाठं पठितुम् अग्रे सरामः। अजन्त पुल्लिङ्ग शब्दाः एतेषां शब्दानां प्रयोगः यत्र सम्भवति तादृशः एकः पाठः अस्ति। एतस्य पाठस्य नाम अस्ति स्वाध्यायान् मा प्रमदः। स्वाध्यायान् मा प्रमदः। स्वाध्यायान् मा प्रमदः इति पाठस्य नाम। पाठस्य नाम किमस्ति? स्वाध्यायान् मा प्रमदः। सुन्दरम्। पाठस्य पाठ्यबिन्दुः अस्ति अजन्त पुल्लिङ्ग शब्दाः। पाठ्यबिन्दुः कः अस्ति? हाँ, गतवर्षे भवन्तः पठितवन्तः, मया सह यथा पाठं पठितवन्तः, अभ्यासं कृतवन्तः। वयं यदा नूतनं पाठं पठामः तर्हि पाठस्य नाम, पाठ्यबिन्दुः, तस्मात् पूर्वं पाठस्य पृष्ठसंख्या एतत् निश्चितरूपेण वदामः। तेन पाठस्य अभ्यासः सरलः भवति, स्मरणे भवति। अस्तु, अधुना वयं पाठं एकवारं पठामः। उच्चारणं पश्यामि अहं भवतां। केषाञ्चन छात्राणाम् अहम् अभ्यासं स्वीकरोमि। अनन्तरं वयं पाठस्य अर्थविषये चिन्तनं कुर्मः। तर्हि सर्वप्रथमं पाठं कः पठितुम् इच्छति? अहं पठामि।
प्राप्तिः पठतु, अनन्तरम् अवनी महोदय, अनन्तरं पुष्पा महोदय। अहं पठितवान् अस्मि गतवर्गे, तथा पठन्तु। सावकाश। आम् महोदय। स्वागतम्। पृष्ठसङ्ख्या 18। पाठस्य बिन्दुः अजन्तपुल्लिङ्गशब्दाः। पाठस्य नाम स्वाध्यायान्मा प्रमदः। समाजः परिवर्तनशीलः। सामाजिकव्यवस्था अपि समये समये परिवर्तते। आधुनिकी शिक्षणव्यवस्था प्राचीनकालस्य शिक्षणव्यवस्थातः भिन्ना अस्ति। इदानीं प्रारम्भिकमाध्यमिकशिक्षार्थं विद्यालयाः, उच्चशिक्षणार्थम् उच्चतरशिक्षार्थं च महाविद्यालयाः, विश्वविद्यालयाः च भवन्ति। परन्तु प्राचीनकाले एतेषां सर्वेषां स्थाने गुरुकुलानि भवन्ति स्म। घने अरण्ये सुरम्ये नदीतीरे जनशून्यासु पर्वतगुहासु च ऋषयः निवसन्ति स्म। तेषां निवासस्थानम् आश्रमः इति नाम्ना प्रसिद्धम् आसीत्। तेषु आश्रमेषु गुरुकुलानि अपि प्रचलन्ति स्म। बहु उत्तमं, पर्याप्तं, प्राप्ति, बहु सुन्दरम्, उत्तमं पठितवती, अभिनन्दनम्। अवनी महोदय, अग्रे अनुवर्तयतु कृपया। तत्र मन्त्रद्रष्टारः ऋषयः आचार्याः च भवन्ति स्म। तेषु कश्चन ऋषिः, कश्चन महर्षिः, कश्चन च ब्रह्मर्षिः भवति स्म। एकक्षणम् अवनी, एकक्षणम्। कश्च इति न पूर्ण, कश्चन, तेषु कश्चन, कश्चन च ब्रह्मर्षिः भवति स्म। सुन्दरम्। इतोपि एकं, यदा वयं पठामः अत्र बोल्ड् अक्षराणि सन्ति, स्थूलाक्षराणि सन्ति पाठ्यं, तत्र किञ्चित् भारं दद्मः। यथा तेषु कश्चन ऋषिः, तेषु कश्चन ऋषिः, कश्चन महर्षिः, कश्चन च ब्रह्मर्षिः भवति स्म। सुन्दरं, बहु उत्तमम्। तेन केवलम् आचार्याः अपितु समाजस्य उन्नायकाः, संस्कारकाः च अभवन्। वसिष्ठः, विश्वामित्रः च प्रसिद्धौ ब्रह्मर्षि आस्ताम्। वाल्मीकिः, वेदव्यासः च महर्षि आस्ताम्। तौ भारतस्य प्राचीनतमौ प्रसिद्धौ कवि अपि आस्ताम्। अनयोः वाल्मीकिः आदिकविः आसीत्। सः आदिकाव्यं रामायणं रचितवान्। सुन्दरं, बहु उत्तमम्, उत्तमः प्रयत्नः। तौ वसिष्ठः, विश्वामित्रः च प्रसिद्धौ ब्रह्मर्षि आस्ताम्। यत्र स्थूलाक्षरशब्दः अस्ति, पाठ्यबिन्दुयुक्तः शब्दः अस्ति, तत्र भारं दद्मः। पाठं श्रुत्वा एव ज्ञानं भवतु, एतस्य पाठ्यबिन्दुः एषः शब्दः। उत्तमम्, उत्तमः प्रयत्नः, अभिनन्दनम्। पुष्पा महोदय, अग्रे पठतु। तस्मात् पूर्वं किञ्चित् अहं वदामि। वयं प्रथमे वर्षे यत् यत् पठितवन्तः तत् स्मरणार्थम् अस्ति अथवा विस्मरणार्थं? विभक्तिं पठितवन्तः, लकारं, धातुं, क्रियापदं पठितवन्तः, तत्सर्वं स्मरणार्थम् अस्ति अथवा विस्मरणार्थम्? तर्हि पश्यन्तु कथं तस्य स्मरणं भविष्यति। घने अरण्ये, घने इति का विभक्तिः, कः शब्दः, किमन्तः शब्दः, अकारान्तः, आकारान्तः, उकारान्तः। अरण्य इति कीदृशः शब्दः? सुरम्ये नदीतीरे, अत्र सुरम्य इति कीदृशः शब्दः? तर्हि अरण्यम् इति शब्दः, अरण्यम्, अरण्ये, अरण्यानि, नपुंसकलिङ्गः।
तर्हि अकारान्त नपुंसकलिङ्ग शब्दः सप्तमी विभक्ति एकवचनं। घन इति शब्दः तस्य विशेषणम् अस्ति। घन इति कीदृशः शब्दः अस्ति? विशेषणं। तर्हि अत्र कः कः शब्दः इतोपि विशेषणरूपेण अस्ति? घने अरण्ये, अत्र घन इति विशेषणम् अस्ति, तर्हि अरण्यम् इति किं भवति? उसको क्या कह सकते हैं? अरण्य को विशेषणेन सह अपरं किं भवति? अरण्य इति शब्दः अस्ति। देखिए, मेरा जो प्रश्न मैं हिंदी में बताता हूँ आपको, थोड़ा समझने में आपको समय लगेगा कि नया पाठ है। तो घने अरण्य, एक शब्द विशेषता बता रहा है, तो दूसरा शब्द ऐसा है जिसकी विशेषता बताई जा रही है। विशेष्य हाँ, विशेष्यम। तो ये चीज आपको अभी पढ़नी नहीं है, लेकिन हमने पीछे पढ़ी हुई, तो इस चीज को भी थोड़ा सा एक कॉर्नर में जगह दे सकते हैं कि विशेषणम और विशेष्यम। तो घने शब्द विशेषणम अस्ति, तर्हि अरण्यम शब्द विशेष्यम, जिसकी विशेषता बताई जा रही। तो मन के कोने में काउंटिंग ये भी चलनी चाहिए। चिंतनम एतदपि अनुवर्तितम भवतु। अतः विशेषण की जो विभक्ति है वो विशेष्य की होती है। अरण्य में सप्तमी है तो घने में सप्तमी, घने में सप्तमी है तो अरण्य में, ये दोनों समान। विशेष्य विशेषण की विभक्ति हमेशा सिमिलर चलती है। जनशून्यासु विशेषणम् अस्ति, पर्वत गुहासु विशेष्यम् अस्ति। सप्तमी विभक्ति अस्ति, अत्र बहुवचनं, तर्हि बहुवचनं। पर्वत गुहा शब्दः पुल्लिङ्गः अथवा नपुंसकलिङ्गः? स्त्रीलिंग। नपुंसकलिङ्ग अपि नास्ति। अहम् अनृतम् उक्तवान् वा असत्यम् उक्तवान् अहं? तर्हि अस्तु, हाँ, एषः शब्दः स्त्रीलिङ्गः अस्ति। तर्हि विशेष्यं स्त्रीलिङ्गम् अस्ति, तर्हि विशेषणमपि स्त्रीलिङ्गे एव भवति। विशेषणस्य विभक्ति सप्तमी बहुवचनम् अस्ति, तर्हि विशेष्यस्य अपि सप्तमी बहुवचनम्। एतत् अग्रे अग्रे स्पष्टं भविष्यति शनैः शनैः, किन्तु तर्हि सप्तमी विभक्ति बहुवचनं, ऋषयः का विभक्तिः, निवसन्ति इति किं पदं, कः धातुः, कः लकारः, कः पुरुषः, किं वचनम्, एतत् सर्वं वक्तुम् आवश्यकता नास्ति। जैसे जैसे आप बोलते जाएंगे इन चीजों पर भी थोड़ा थोड़ा विचार बोलते बोलते ही चलना चाहिए मन में। यहाँ पर जो जो नया आता है उसको हम आगे पढ़ेंगे। जैसे कश्चन शब्दः प्रथमवारम् आगच्छति, कश्चन अथवा कश्चन, कश्चन, ऋषिः, महर्षिः, ब्रह्मर्षिः पाठ्यबिन्दु शब्दः। अस्तु, एतत् सर्वमपि वयं किञ्चित् किञ्चित् ध्याने स्थापयामः। अस्तु, पुष्पा महोदय अनुवर्तयतु। वस्तुतः भारतीय शिक्षण परंपरायाः किञ्चित् वैशिष्ट्यम् अस्ति। शिशुः मातृगर्भे स्थितः संवर्धनकालतः एव शिक्षां प्राप्नोति। अतः माता तस्य प्रथमः गुरुः भवति। जन्मानन्तरं पिता अन्ये च ज्येष्ठाः जनाः तस्य गुरवः भवन्ति। एवं शिशुः बाल्यकाले गृहे एव प्राथमिकीं शिक्षां प्राप्नोति। यथा समयं तस्य उपनयन संस्कारः भवति। उपनयनानन्तरं वटुः गुरुकुले प्रवेशम् अर्हति। ते च वटवः ऋषीणां मार्गदर्शनेन स्वविषये निष्णाताः भवन्ति। गुरुकुलस्य वातावरणं शान्तिप्रदं भवति। आश्रमं परितः विविधाः पर्याप्तं, बहु उत्तमः, उत्तमः प्रयत्नः। उपनयनानन्तरं वटुः गुरुकुले प्रवेशम्। अग्रे किं लिखितमस्ति? कः शब्दः अस्ति?
अर्हति क्रियापदमस्ति। किं क्रियापदमस्ति? अर्हति अर्हति। उपरि अक्षरं भवति, तस्य उच्चारणं वयं प्रथमं कुर्मः। अहर्ति न, अर्हति। अर्हति इत्युक्ते योग्यः भवति, शक्नोति इति क्रियापदं, पर्यायवाची। अर्हति, शक्नोति। यदा कुत्रचित् नियुक्तिः अथवा वेकेन्सी भवति तत्र अर्हता इति लिखन्ति, अथवा विद्यालये प्रवेशः आवश्यकः तत्र ते लिखन्ति अर्हता इत्युक्ते योग्यता। का योग्यता आवश्यकी? शिल्पा महोदय अग्रिमम् अनुच्छेदं पठतु। महोदय, गुरुकुलस्य वातावरणं शान्तिप्रदं भवति। आश्रमं परितः विविधाः वृक्षाः लताः च शोभन्ते। तत्र हरिणाः, मयूराः, अन्येऽपि च वन्यजन्तवः स्वच्छन्दं भ्रमन्ति। तत्र गावः अपि भवन्ति। छात्राः गुरूणां गवां च सेवां कुर्वन्ति। ते आश्रमनियमान् श्रद्धया पालयन्ति। वैदिककाले पौराणिककाले च गुरुकुलस्य प्रसिद्धिः अधिका आसीत्। न केवलं राजपुत्राः किन्तु ऋषिपुत्राः, श्रमिकपुत्राः अपि गुरुकुले पठन्ति स्म। ते गुरुकुलात् सर्वविधां शिक्षां प्राप्य राष्ट्रस्य आदर्शनागरिकाः भवन्ति स्म। उत्तमं, बहु सुन्दरम्, उत्तमम्। अक्षय महोदय अग्रे पठतु कृपया। अन्यः कः पठितुम् इच्छति अत्र नाम स्थापयितुं शक्नोति चैट् बाक्स् मध्ये, अन्यथा अहं नाम वदामि। अक्षय महोदय पठति? कृपया। तत्र पठित्वा ते न केवलं वेदोपनिषत् पुराणदर्शनादिशास्त्रेषु किन्तु नानाविधासु शिल्पकलासु शस्त्रविद्यासु चापि पटवः भवन्ति स्म। अर्जुनः धनुर्विद्यायां पटुः आसीत्। भीमः दुर्योधनः च गदाविद्यायां पटुः आस्ताम्। कौरवपाण्डवानां गुरुः द्रोणाचार्यः एकलव्यस्य अपि गुरुः आसीत्, परन्तु एकलव्यः गुरुकुले न पठितवान्। द्रोणाचार्यस्य प्रतिकृतिः एव तस्य गुरुः आसीत्। गुरुकुले पठित्वा कश्चन नेता महोदय स्क्रीन् दर्शयतु कृपया। गुरुकुले पठित्वा कश्चन नेता भवति स्म, कश्चन वक्ता भवति स्म, कश्चन च योद्धा भवति स्म। पर्याप्तम्, उत्तमम्, उत्तमं, बहु सुन्दरं। श्वेता महोदय अग्रे पठति भवती? आं महोदय। कृपया पठतु। महोदय अहं न शृणोमि। श्रुतवती। न कहाँ जानाति? से पढ़ने का है? न गुरुकुले महोदय, हम कहिए। गुरुकुले पठित्वा कश्चन नेता भवति स्म इति वाक्यं पूर्णम्, अन्तिमपर्यन्तम्। आमाम्, अग्रे पठामि। घने अग्रे। अरण्ये। आम्, सान्दीपनि। घने अरण्ये नास्ति महोदय। न न न, द्वितीयपृष्ठे चलामः। आमाम्। न महोदय, पहला पैराग्राफ है। अस्तु, अधुना तिष्ठतु। शुचिः आमाम्। भवती पठति वा अग्रे? उन्नति महोदय आं महोदय। पठति भवती? आम्।
कृपया पठतु। आम्। अन्ये सर्वे ध्यानं स्थापयन्तु। वयं कुत्र चलामः? सान्दीपनि महर्षेः गुरुकुले पठित्वा कृष्णः बलरामः च योद्धारौ अभवताम्। तौ वक्तारौ नेतारौ अपि अभवताम्। तस्मिन् गुरुकुले दरिद्रः सुदामा अपि अपठत्। कृष्णः सुदामा च बन्धुः आस्ताम्। तयोः मैत्री इतिहासप्रसिद्धा अस्ति। अनेन स्पष्टं भवति यत् गुरुकुले भूपतेः दरिद्रस्य च सूनवः सार्धम् एव पठन्ति स्म। तेषां मध्ये समानता आसीत्। उच्चनीचभावस्य तत्र सर्वथा अपि अवकाशः न आसीत्। सौहार्दपूर्णे वातावरणे स्थित्वा छात्राः विविधविद्यानां वेत्तारः भवन्ति स्म। उत्तमं, बहु सुन्दरं। धन्यवादः। रमेश महोदय, भवान् पठति वा? इदानीं पठामि। आम्। हा, अन्तिमं परिच्छेदम्। प्राचीन काले की शिक्षा केवलं गुरुकुलम यावत् सीमिता न भवति स्म। गुरुकुलात् प्रतिनिवृत्य गृहस्थाश्रमं प्राप्य अपि स्नातकाः आजीवनं स्वाध्याये निरताः भवन्ति स्म। अतः एव समावर्तन समारोहे गुरुः उपदिशति स्म। सत्यं वद, धर्मं चर, स्वाध्यायान् मा प्रमदः इति। सुन्दरं, बहु उत्तमम्। एषः पाठः अस्ति। अत्र पाठस्य नाम अस्ति स्वाध्यायान् मा प्रमदः। स्वाध्यायान् मा प्रमदः। अधुना वयं पश्यामः पाठं। यद्यपि अहं पुनः पुनः सर्वान् पठितुं वक्तुं शक्नोमि, किन्तु समयः अधिकः गच्छति। अतः एकम् एव पाठं वयं सर्वान् पठितुं न वदामः। आगामी वर्गे सर्वेभ्यः एकैकशः अवसरं दद्मः। सम्यक् भवति वा? अथवा एतमेव पाठं सर्वैः पाठयामि? भवन्तः किम् उचितं चिन्तयन्ति? एतं पाठं पुनः पठितुं वदामि अथवा सर्वे नूतनं पाठम् अग्रे पठन्तु? नूतनं पाठं एकवारम् अत्र अहं पाठितवान् अस्मि। इत्युक्ते एषः पाठः सर्वैः अपि गृहे स्वयं पठनीयः एवम् एव। कदाचित् श्वः कस्य अपि नाम स्वीकरोमि परीक्षणार्थं, तर्हि सम्यक् पठनम् आवश्यकं, सम्यक् अभ्यासः आवश्यकः। अस्तु, तर्हि एतं पाठम् अहम् अधुना बोधयितुम् अग्रे सरामि। अत्र पाठस्य शीर्षकम् अस्ति स्वाध्यायान् मा प्रमदः। यदि शीर्षकस्य पदच्छेदं कुर्मः, पदच्छेदम् इत्युक्ते पदस्य विच्छेदम। दो पद है, दो पद मिलकर के एक पद बना हुआ है, स्वाध्यायान् मा। वस्तुतः स्वाध्यायान् मा एतादृशः कोऽपि शब्दः नास्ति। तर्हि किम् अस्ति? शब्दद्वयस्य मेलनेन स्वाध्यायान् मा इति शब्दः निर्मितः अस्ति। ये जो शब्द दिखाई दे रहा है स्वाध्यायान् मा, तो ऐसा कोई शब्द किसी विभक्ति में नहीं बनता है, फिर भी यहाँ पर दिख रहा है। इसका मतलब कोई दो शब्द की जोड़ी, गठबंधन की सरकार यहाँ पर बनी हुई है। आप देख सकते हो उसको, स्वाध्यायान् मा। चैट बॉक्स उपयोगम सर्वे जानन्ति खलु? आम अथवा न? आम्। हाँ, ये जानन्ति। एकवारम् आम् इति लिखन्तु चैट बॉक्स मध्ये, तर्हि अहम् अवगच्छामि। 2 3 4
पंच षट चतुर्दश जनाः जानन्ति, अधुनापि 9 जनाः न जानन्ति। चैट बॉक्स उपयोगं यः जानाति आम् इति लिखतु कृपया। सप्तदश जनाः अधुनापि सन्ति केचन। अस्तु, तर्हि हम चैट बॉक्स मध्ये एव स्थापयामि। स्वाध्यायान्मा इति शब्दद्वयस्य मेलनेन एकः शब्दः निर्मितः भवति। स्वाध्यायात् मा तथा प्रमदः इति भिन्नं क्रियापदम्। स्वाध्यायात् तथा मा इति मिलित्वा भवति स्वाध्यायान्मा, तथा क्रियापदमस्ति प्रमदः। प्रमदः, प्रमदः इत्यस्य अर्थः अस्ति प्रमादं करोतु। प्रमदः इत्यस्य अर्थः अस्ति प्रमादं करोतु, आलस्यं करोतु। किन्तु तस्मात् पूर्वं कः शब्दः अस्ति? मा। मा इत्युक्ते निषेधः। प्रमादं मा करोतु, प्रमादं आलस्यं मा करोतु, उपेक्षां मा करोतु। कस्मात् मा प्रमदः? स्वाध्यायात् मा प्रमदः। स्व अध्ययनात् स्वाध्यायात् प्रमादं मा कुरु, आलस्यं मा कुरु। स्वाध्यायात् मा प्रमदः इत्युक्ते किं? स्वाध्यायात् प्रमादं मा कुरु, स्वाध्यायात् आलस्यं मा कुरु। अस्तु, प्रमदः इति कः लकारः अहं न पृच्छामि। भवतां सर्वेषां कृते अहं न पृच्छामि। किमर्थम्? एतत् अस्माकं पूर्वपाठ्यक्रमे न आगतम् अस्ति। पूर्वपाठ्यक्रमात् किञ्चित् भिन्नम् अस्ति, अतः अहं स्वयम् एव चैट बॉक्स मध्ये लिखामि। प्रमदः, अत्र किम् अस्ति? प्र उपसर्गः अस्ति इति सर्वे अवगच्छन्ति। तथा मद धातुः अस्ति। कः धातुः अस्ति? मद। हाँ, सामान्य रूपेण आज्ञार्थे कः लकारः भवति? आज्ञार्थ लोट लकार भवति। सामान्य रूपेण लोट लकार। किन्तु शास्त्रेषु कुत्रचित् विशिष्ट अर्थे, विशिष्ट प्रसंगे विशिष्टः लकारः अपि भवति। एषः विशिष्टः प्रयोगः अस्ति, नियमितः रेग्युलर सामान्य प्रयोगः नास्ति इति स्मरन्तु। यदा मद अथवा अन्यः कोऽपि धातुः अस्ति तस्मात् पूर्वं निषेध अर्थे मा इति शब्दस्य प्रयोगः भवति। कः शब्दः? मा। निषेध अर्थे मा, तदा एतादृशः प्रयोगः भवति। तर्हि अत्र लुङ् इति एकः नूतनः लकारः अस्ति भवतां परिचयार्थम्। यद्यपि लकारः पुरातनः, प्राचीनकाले एव निर्मितः, किन्तु भवतां परिचये नूतनः। लुङ् लकारः अस्ति, तस्य मध्यमपुरुषः। मध्यमपुरुषविषये भवन्तः जानन्ति एव। मध्यमपुरुषः, तस्य एकवचनस्य एतत् रूपम् अस्ति। प्र उपसर्गः मद धातुः, तस्य लुङ् लकार मध्यमपुरुष एकवचनस्य रूपम्। मा प्रमदः, प्रमादं मा कुरु, आलस्यं मा कुरु इति भावः। मा प्रमदः। तर्हि स्वाध्यायात् प्रमादं मा कुरु। प्रमदः इत्यत्र कः लकारः? लुङ् लकार। लुङ् लकारः सुन्दरं। मध्यम पुरुषः एकवचनम्। मध्यम पुरुष एकवचनम्। हाँ, अश्विनी महोदय, प्रमदः एतस्य पदस्य परिचयं वदति वा?
आम् प्रमदः प्र उपसर्ग अस्ति प्र अधिकं मद लुङ् लकार मध्यम पुरुष एकवचनम् सुन्दरं, बहु उत्तमं। रेखा महोदया, स्वाध्यायान्मा अत्र कौ शब्दौ स्तः? पद पदच्छेदं पदस्य पदयोः विग्रहं करोति वा? स्वाध्यायात् अधिकं मा स्वाध्यायात् मा मतलब सुन्दरं स्वाध्यायान् मा। सुन्दरं। स्वाध्यायात् इति पदस्य विभक्तिं कः वदति? अहं वदामि पञ्चमी एकवचनं। पञ्चमी एकवचनं। तर्हि स्वाध्याय शब्दस्य पञ्चमी विभक्त्याः एकवचनं, द्विवचनं, बहुवचनम् इति रूपाणि कः वदति? शिल्पा महोदय, भवती वदति वा? श्वेता महोदय, भवती वदति वा? स्वाध्याय शब्दस्य पञ्चमी विभक्तिः एकवचनं, द्विवचनं, बहुवचनं। कृपया। स्वाध्यायात् स्वाध्यायोः स्वाध्यायात् स्वाध्यायोः ऐसा होगा पञ्चमी विभक्ति। स्वाध्यायेषु पञ्चमी। पंचमी आम स्वाध्यायात् स्वाध्यायाभ्यां स्वाध्यायाभ्यः स्वाध्यायेभ्यः सुन्दरम्, उत्तमं। स्वाध्यायात् स्वाध्यायाभ्यां स्वाध्यायेभ्यः। उत्तमः प्रयत्नः। धन्यवादः। कामाक्षी महोदया, भवती स्वाध्याय शब्दस्य एकवचनस्य रूपाणि वदति वा? प्रथमा एकवचनं, द्वितीया एकवचनं, तृतीया, पञ्चमी, सप्तमी पर्यन्तम्। आं महोदय। स्वाध्यायः, स्वाध्यायं, स्वाध्यायेन, स्वाध्यायाय, स्वाध्यायात्, स्वाध्यायस्य, स्वाध्याये, सप्तमी संबोधनं। स्वाध्याय, हे स्वाध्याय स्वाध्याय, संबोधनं। हे स्वाध्याय इति संबोधनं। सुन्दरम्। एवं रूपाणि भवन्ति। एतत् सर्वमपि किञ्चित् किञ्चित् पुनरावर्तनम् आवश्यकं। मध्ये मध्ये यदा पठामः तदा एतादृशं कर्तव्यं। यथा वयं वनं गच्छामः, भ्रमणार्थं वाटिकां गच्छामः, तर्हि उत्तमः वृक्षः दृश्यते, तर्हि वयं किं कुर्मः? वाटिकायां भ्रमणार्थं गच्छामः, उत्तमः वृक्षः अस्ति मार्गे, तर्हि वयं किं कुर्मः? स्पर्शं कृत्वा गच्छामः खलु। मार्गे इतोपि किमपि नूतनं वस्तु दृश्यते, तर्हि यथा वयं मार्गे गच्छामः, मध्ये मध्ये यत् यत् रोचते तस्मै वयं तत्र वयं तं वस्तु स्पर्शं कृत्वा गच्छामः, तस्य वस्तुनः स्पर्शं कृत्वा गच्छामः। तथैव अत्रापि यथा यथा वयं अग्रे गच्छामः, मध्ये मध्ये एकं द्वयं शब्दत्रयं वा एवं स्पर्शं कृत्वा गच्छामः। अत्र कः शब्दः, किं प्रातिपदिकं, का विभक्तिः, किं वचनं, तर्हि तेन मस्तिष्कं सक्रियं भवति, तद्विषये जागरूकं भवति। स्वाध्यायात् मा प्रमदः। स्वाध्याय शब्दस्य विभक्तिं ज्ञातवन्तः। प्रमदः इति पदस्य लकारं, वचनं, पुरुषं च ज्ञातवन्तः। मध्ये एकः शब्दः अस्ति। कः शब्दः अस्ति सः? मा। कः शब्दः अस्ति? मा। मा शब्दस्य कः अर्थः? निषेधः। मत् निषेध। तर्हि मा इति शब्दस्य का विभक्तिः इति जानन्ति वा? कोऽपि जानाति वा? द्वितीया। अस्तु, भवन्तः अनुमानं मा कुर्वन्तु, अहम् एव वदामि। मा इति शब्दः अव्ययम् अस्ति। अव्ययम्। मा इति शब्दः कीदृशः अस्ति? अव्ययम् अस्ति। अव्ययः इत्युक्ते तस्य शब्दस्य परिवर्तनं कुत्रापि न भवति। विभक्ति मध्ये परिवर्तनं न भवति, लकारे परिवर्तनं न भवति, वचने अपि परिवर्तनं न भवति। समानरूपेण तिष्ठति। स्त्रीलिंगे, पुल्लिंगे, नपुंसकलिंगे समानं। प्रथमा विभक्ति, द्वितीया, तृतीया, पंचमी, सप्तमी विभक्ति समानं।
विभक्तिषु अपि वचनानि भवन्ति तत्रापि समानं, लकारे अपि परिवर्तनं न भवति। ठीक है, तो मा इति सर्वदा मा इत्येव भवति। अस्तु, स्वाध्यायात् प्रमादं मा कुरु, मा कुरु इति सामान्यः अर्थः। अधुना अर्थः स्पष्टः सर्वेषाम्? आम्। आम्। तो इस पाठ में हम स्वाध्यायात् प्रमाद, स्वाध्याय से प्रमाद मत करो, स्वाध्याय में प्रमाद मत करो, ये हम पढ़ेंगे। ठीक है, लेकिन ये वाक्य किसी ने बोला है, कहीं शास्त्र से लिया या क्या है इति विषये वयं पाठस्य अन्ते पठिष्यामः, किन्तु अत्र अहं परिचयं कारयामि। अस्माकं सनातन सत्य सनातन वैदिक धर्मस्य, हिंदू धर्मस्य, सनातन धर्मस्य ये आधारभूताः ग्रन्थाः सन्ति। तत्र वयं श्रीमद् भगवद्गीतां तु सम्यक् रूपेण जानीमः। सर्वे अपि जानन्ति खलु? श्रीमद् भगवद्गीता अस्माकम् आधारग्रन्थः अस्ति एव, अत्र संशयः नास्ति। किन्तु श्रीमद् भगवद्गीतातः अपि पूर्वं ये ग्रन्थाः सन्ति तेषां विषये अपि परिचयः आवश्यकः। अस्माकं ऋषीणां मुनीनां ये तपस्यापूर्वकं येषां ग्रन्थानां रचनां कृतवन्तः तेषामपि ज्ञानम् आवश्यकम्। अपि च संसारस्य आरम्भे, सृष्टिरचनायाः प्रारम्भे भगवान् स्वयं साक्षात् भगवान् येषां ग्रन्थानां ज्ञानं, येषां शास्त्राणां ज्ञानं ऋषिभ्यः दत्तवान्, तेषां चतुर्णां वेदानाम् अपि नामानि ज्ञाने आवश्यकानि। तर्हि तेषां वेदानां नाम अस्ति ऋग्वेदः, यजुर्वेदः, सामवेदः, अथर्ववेदः। चत्वारः वेदाः सन्ति। यथा एका संस्था अस्ति, एका कंपनी अस्ति, सा एकस्य यन्त्रस्य निर्माणं करोति, चलभाषस्य निर्माणं करोति। चलभाषस्य आरम्भे सा कंपनी किं ददाति? एतस्य प्रयोगार्थम् एकं मैन्युअल ददाति खलु? कथम एतस्य उपयोगः करणीयः, कथम एतस्य प्रयोगः करणीयः, कथम च प्रयोगः न करणीयः, कथम प्रयोगं करोति तर्हि एतस्य लाभः भवति, कथम प्रयोगं करोति तर्हि एतस्य हानिः संभवति। तस्य मैन्युअल पुस्तकस्य आधारेण वयम् एतस्य प्रयोगविषये जानीमः। सत्यं खलु? तर्हि कंपनी मैन्युअल निर्माणं करोति, सा प्रोडक्ट निर्माण अनन्तरं करोति, अनन्तरं ददाति, अथवा निर्माणं प्रथमं करोति अनन्तरं प्रोडक्ट निर्माणं कृत्वा प्रोडक्ट अथवा वस्तु अस्ति तेन सह ददाति। किं करोति कंपनी? जब हम मोबाइल खरीदते हैं तो मोबाइल खरीदने के साथ साथ मैनुअल मोबाइल आपको पहले बेच देती है और मैनुअल बाद में, कई वर्षों बाद में देती है, या उसी के साथ देती है? उसी के साथ एव ददाति, सह ददाति। तर्हि तस्य प्रकाशनं तस्मात् पूर्वम् अथवा तेन सह एव भवति खलु? तस्मात् पूर्वं। तर्हि वेदानाम् अपि प्रकाशनं यदा संसारस्य सृष्टेः आरम्भः अभवत् तस्मिन् समये चतुर्णां पवित्र हृदयानां, पवित्र अंतःकरणानां ऋषीणां हृदये दत्तवान। जब संसार बनाया, सृष्टि बनाई, तो उस समय भगवान ने 4 पवित्र अंतःकरण वाले ऋषियों के हृदय में ऋग्वेद, यजुर्वेद, सामवेद और अथर्ववेद का ज्ञान दिया। ठीक है, महाभारत का युद्ध हुआ है 5000 वर्ष पहले, कलयुग के प्रारंभ में। सृष्टि की आरंभ की जो गणना है मनुस्मृति आदि शास्त्रों के आधार पर है। एक सामान्य जो गणना, प्रतिदिनं वयं देवयज्ञ अथवा प्रत्येकं विशिष्ट कार्येषु वयं अग्निहोत्रं यज्ञ कर्म कुर्मः, देवपूजनं कुर्मः। तत्र अस्माकं पारंपरिकाः ये पुरोहिताः भवन्ति, यज्ञ कर्म कारयन्ति, ते एकं संकल्प मंत्रं, संकल्प पाठं वदन्ति। तस्य आधारेण ज्ञानं भवति सृष्टेः उत्पत्ति कदा अभवत्, इस सृष्टि की रचना कैसे हुई, कब हुई, वो वर्णन वहां पर संकल्प में मिलता है।
तस्य आधारेण सृष्टेः रचनाकालः अस्ति 1 अरब कितना 1 अरब 96 करोड़ 1 अरब 96 करोड़ 8,53,122 इतने वर्ष 21 या 22 इतने वर्ष इस सृष्टि की उत्पत्ति को हुए हैं। 1 अरब 96 करोड़ 8,53,121 या 22 इतने वर्ष पूर्व जब सृष्टि हुई, क्योंकि अभी गुड़ी पड़वा आएगा जब नया वर्ष शुरू होता है, तो इतने वर्ष पूर्व सृष्टि बनी है, तो उसका मैन्युअल जो वेद शास्त्र है वो कितने पुराने होंगे? उसी समय से, सृष्टि के आरंभ से। तो वो आज तक हमारा मार्गदर्शन करते, और उन्हीं वेदों के व्याख्यान के रूप में अनेक सारे ग्रंथ ऋषि मुनियों ने लिखे, प्रतिपादित किए उनकी सहायता के लिए, जो कि हमको सामान्य मनुष्यों को भी उनकी भाषा के अनुसार समय समय पर समझाते हैं। तो उन्हीं में से एक ग्रंथ है उपनिषद। ब्राह्मण ग्रंथ है, आरण्यक ग्रंथ है, उपनिषद है, कल्पशास्त्र है, दर्शन शास्त्र है। वेद के ये 6 अंग है, व्याकरण, शिक्षा, व्याकरण, निरुक्त, छंद, ज्योतिष और कल्प, ये अंग है, और 6 दर्शन शास्त्र आदि है उपांग। तो इन सभी ग्रंथों की जब रचना की, उनमें से एक ग्रंथ है उपनिषद, और उस उपनिषद ग्रंथ, उपनिषद भी 11 उपनिषद प्रामाणिक माने जाते हैं, 11, और बाकी सब भी समय समय पर अन्य विद्वानों के द्वारा रचित हुए हैं। तो ये उपनिषदों में ये वाक्य आया है, स्वाध्यायात मा प्रमदः। छात्र जब गुरुकुल में विद्या अध्ययन के लिए जाता था, उसका वर्णन यहाँ पाठ में हमने पढ़ा। उस विद्याभ्यास को पूरा करता है और संपन्न करके जब स्नातक बन के तैयार होता है, यदा सह वटुः सह शिष्यः स्नातकः भवति विद्याध्ययनं संपन्नं करोति गृहस्थाश्रमं प्रवेशं कर्तुं प्रवेष्टुं यदा सह गुरुकुलात् प्रस्थानं करोति तदा समावर्तन काले, समावर्तन संस्कार समये गुरुः एतं वाक्यं वदति, एतत् वाक्यं वदति, एतम् उपदेशं ददाति। सत्यं वद, धर्मं चर, स्वाध्यायात मा प्रमद। और भी उसको जीवन में क्या क्या कर्तव्य करने हैं, क्या नहीं करने, उनका उपदेश गुरु उनको देते हैं। उसी में से एक वाक्य स्वाध्यायान मा प्रमद, इसको हमारे पाठ का शीर्षक के रूप में यहाँ स्वीकार किया गया है। एषा भूमिका अस्ति। अस्तु अधुना वयम् अग्रे चलामः। समाजः परिवर्तनशीलः। समाजः कीदृशः? परिवर्तनशीलः। समाजः परिवर्तनशीलः। अत्र यदि क्रियापदम् आवश्यकं तर्हि वयं किं क्रियापदं स्थापयितुं शक्नुमः? परिवर्तनशीलः अस्ति। वर्तते अथवा अस्ति। भवति। समाजः परिवर्तनशीलः अस्ति। सम्यक्। समाजः परिवर्तनशीलः। परिवर्तनशील इत्युक्ते परिवर्तन स्वभावयुक्तः। समये समये तस्य परिवर्तनं भवति इति तात्पर्यम्। समाजः परिवर्तनशीलः अस्ति तर्हि किं भवति? तत्र समये समये परिवर्तनं भवति। यथा समाजः परिवर्तनशीलः अस्ति तथैव सामाजिक व्यवस्था अपि समये समये परिवर्तते। सामाजिक व्यवस्था अपि किं भवति? समये समये परिवर्तते। परिवर्तते इति नूतनं क्रियापदम्। एतादृशानि इतोपि क्रियापदानि वयं पठितवन्तः वा? आम्। मनेपदी क्रिया। मनेपदी क्रियापद। रोचते। रोचते की तरह चलेगी। इतोपि रोचते, रोचन्ते। भाषते, रोचते, भाषन्ते। सुंदरं। स्मरन्ति सर्वेपि। सुंदरं। हाँ, रोचते, रोचेते, रोचन्ते। रोचते, रोचेते, रोचन्ते। मोदते, मोदेते,
कंपते, कंपेते, कंपन्ते, कंपन्ते एवं एव एतेषां व्यवहारः भवति, रूपप्रयोगः भवति। सुन्दरम्। रोचते, रोचेते, रोचन्ते, मोदते, मोदेते, मोदन्ते, तथैव परिवर्तते, परिवर्तेते, परिवर्तन्ते परिवर्तन्ते सुन्दरं, परिवर्तन्ते, उत्तमं, बहु सुन्दरं। हाँ, तर्हि सामाजिक व्यवस्था एकवचनम् अस्ति, अतः परिवर्तते इति एकवचनम्। एषः वर्तमानकालस्य एव प्रयोगः अस्ति, लट् लकारस्य एव प्रयोगः अस्ति। सामाजिक व्यवस्था अपि समये समये परिवर्तते। आधुनिकी शिक्षण व्यवस्था, आधुनिक समयस्य शिक्षण व्यवस्था प्राचीन कालस्य शिक्षण व्यवस्थातः, प्राचीन कालस्य शिक्षण व्यवस्थातः भिन्ना अस्ति। व्यवस्थातः, तः इति एकः प्रत्ययः पठितवन्तः वा गतवर्षे वयम् एतस्य विषये? पंचमी विभक्ति प्रत्यय। भेद अर्थे पंचमी विभक्ति ही भवति, अलग होना, भिन्नता, इस अर्थ में पंचमी विभक्ति ही भवति। तर्हि तस्य अर्थे एव एषः तः इति प्रत्ययः। सामाजिक व्यवस्था अस्ति, सा आधुनिक कालस्य सामाजिक व्यवस्था तथा प्राचीन कालस्य सामाजिक व्यवस्था। तर्हि आधुनिक कालस्य सामाजिक व्यवस्था प्राचीन कालस्य सामाजिक व्यवस्थातः भिन्ना अस्ति, परिवर्तते। एवमेव शिक्षण व्यवस्था अपि आधुनिक कालस्य शिक्षण व्यवस्था, प्राचीन कालस्य शिक्षण व्यवस्था। तर्हि आधुनिक कालस्य शिक्षण व्यवस्था प्राचीन कालस्य शिक्षण व्यवस्थातः भिन्ना अस्ति, पृथक् अस्ति, अलग अस्ति। भेदः अस्ति तत्र। कथं भेदः अस्ति? प्राचीन काले सर्वेषाम् अध्ययनार्थं लघुः बालकः भवति, ज्येष्ठः भवति, युवकः भवति, सर्वेषां कृते समानः शिक्षणव्यवस्थायाः नियमः आसीत्। यदा वटुः, यदि ब्राह्मणपुत्रः अस्ति तर्हि 5 वर्षे 6 वर्षे, क्षत्रियपुत्रः अस्ति तर्हि किञ्चित् ज्येष्ठः, एवं 5, 7, 8 वर्ष भिन्न भिन्न वर्षेषु गुरुकुलगमनस्य नियमः आसीत्। किन्तु एकवारं गुरुकुले प्रवेशं करोति तर्हि आजीवनं यावत् पर्यन्तं तस्य पूर्णं शिक्षणं न भवति तस्मिन् एव गुरुकुले सः विद्याध्ययनं करोति। सम्पूर्णम् अपि विद्याध्ययनं तस्मिन् एकस्मिन् एव गुरुकुले भवति स्म। किन्तु अधुना व्यवस्था तथा अस्ति वा? न। एकवारं चिन्तनं कुर्वन्तु। प्राचीनकालस्य कं महापुरुषं वयं स्मरामः? भगवन्तं श्रीरामचन्द्रं स्मरामः खलु? भगवान् श्रीराम गुरुकुले पठितवान् आसीत्। श्रीकृष्ण भगवान श्रीराम, सुंदरम, श्रीकृष्णं स्वीकुर्मः। भगवान श्रीकृष्णः कस्मिन्, उत्तमं, भगवान श्रीकृष्णः कस्मिन् कस्यां शिशुवाटिकायां पठितवान् आसीत्? शिशुवाटिका, अंगनवाड़ी नाम जानाति वा कोऽपि? अंगनवाड़ी आसीत्। अस्तु, अंगनवाड़ीं समाप्य कस्मिन् प्राथमिक विद्यालये पठितवान् आसीत्? LKG, UKG, कस्मिन्? गुरुकुले एव। सन्दीपनी ऋषेः आश्रम। अस्तु, प्राथमिक विद्या समाप्ता, माध्यमिक शिक्षणं कुत्र प्राप्तवान्? गुरुकुले एव, आश्रमे एव। माध्यमिक उच्च माध्यमिक शिक्षणमपि प्राप्तवान् स्यात्। अनन्तरं महाविद्यालय, कॉलेज शिक्षणं कस्मिन् विद्यालये प्राप्तवान्? गुरुकुले। इत्युक्ते एकवारं प्रवेश अनन्तरं सम्पूर्णमपि विद्याध्ययनम् एकस्मिन् एव स्थाने कृतम्। अस्तु, भगवान् श्रीकृष्णः एकं त्यजामः। अनन्तरम् अर्जुनः, युधिष्ठिरः, भीमः, नकुलः, सहदेवः, 5 अपि पाण्डवाः, 100 अपि कौरवाः कस्मिन्, कस्याम् अंगनवाड़ी केन्द्रे वा शिशुवाटिकायां पठितवन्तः? द्रोणाचार्यस्य। अस्तु, एषः तु महाभारतकाल। प्राचीनकाले भगवान् श्रीरामः कस्मिन् अंगनवाड़ी केन्द्रे, कस्यां शिशुवाटिकायां पठितवान्? वसिष्ठमुनेः आश्रमः। वसिष्ठमुनेः आश्रमः। तदा
इदानीं भेदः नासीत्, किन्तु अधुना तु वयं सर्वं जानीमः। बालकः 3 वर्षीयः भवति तर्हि वयं LKG UKG अथवा इतोपि KG एकं नूतनम् आगच्छति, प्ले विद्यालय, प्ले स्कूल्, तत्र प्रेषयामः। अनन्तरं प्रथमवर्गः, द्वितीयवर्गः, पञ्चमीपर्यन्तं साधारणप्राथमिकवर्गः, 6 7 उच्चप्राथमिकवर्गः, 8 9 माध्यमिकवर्गः, 10 11 हायर सेकेंडरी, उच्च माध्यमिक अथवा उच्चतर माध्यमिक विद्यालयः, अनन्तरं BA BCom BSc अथवा BBA एतादृश स्नातकवर्गाः महाविद्यालये भवन्ति। महाविद्यालये एव MA अथवा पोस्ट ग्रेजुएशन अपि भवति, PhD इत्यादिकं विश्वविद्यालयेषु। तर्हि एतादृशी व्यवस्था अस्ति। तर्हि अधुना भिन्न भिन्न शिक्षण स्तरार्थं भिन्न भिन्न विद्यालयानां व्यवस्था अस्ति, किन्तु प्राचीन काले एका एव व्यवस्था आसीत्। तर्हि एतस्य कालस्य या व्यवस्था सा प्राचीन कालस्य शिक्षण व्यवस्थातः भिन्ना अस्ति। सत्यं खलु अथवा न? आम् सत्यं। तर्हि इदानीं का व्यवस्था अस्ति? इदानीं प्रारम्भिक माध्यमिक शिक्षार्थं विद्यालयाः भवन्ति, उच्च शिक्षार्थं उच्चतर शिक्षार्थं च। उच्च उच्चतर, तर इति शब्दस्य अर्थः अस्ति किञ्चित् अधिकम्, अथ उच्च उच्चतर उच्चतम एवं विभिन्न लेवल स्तराणि सन्ति। प्रथमस्तरः उच्च, द्वितीयस्तर इतोपि अधिकः स्तर उच्चतर, सर्वेभ्यः अधिकः उच्चतम। नाम श्रुतवन्तः स्युः सर्वोच्च न्यायालयः अथवा सर्वोच्च इत्युक्ते उच्चतमः न्यायालयः वदन्ति खलु। हाँ, तो 2 में से उच्च है तो उच्चतर और सब में से उच्च है तो उच्चतम। हाँ। उच्चतर शिक्षणार्थं महाविद्यालयः विश्वविद्यालयाः च भवन्ति, परन्तु प्राचीन काले एतेषां सर्वेषां स्थाने गुरुकुलानि भवन्ति स्म। भवन्ति स्म, भवन्ति इति कः लकारः, कः वदति? लट् भवन्ति। लकारः बहुवचनं। लट् लकार लट् बहुवचन। लकार बहुवचनं। प्रथम पुरुष बहुवचन। प्रथम पुरुष कः धातुः? बहुवचन। कः धातुः? भूधातु। भूधातुः लोट् लकारः प्रथम पुरुष बहुवचनं। सत्यं खलु? न लट् लकार। लट् लकार। लट् लकारे न लट् लकारे भवन्तु। लोट् लकारः भवन्तु। कः उक्तवान् लोट् लकारः अस्ति? लोट् लकार भवतु अस्ति। हाँ, लोट् लकारः भवतु अस्ति, लोट् लकारः नास्ति, लट् लकारः वर्तमानकाले। भवन्ति, प्राचीन काले गुरुकुलानि भवन्ति इति वर्तमानकालस्य रूपं, किन्तु भवन्ति अनन्तरम् एकं पदम् अस्ति स्म। स्म इति अपि अव्ययम्। अधुना अव्ययानां चर्चां कृतः। स्म इति योजयामः तर्हि तद् एव वाक्यं प्राचीनकालस्य भवति, भूतकालस्य भवति। स्म इति स्थापयामः तर्हि वर्तमानकालस्य वाक्यम् एव भूतकाले परिवर्तितं भवति। आपने एक भस्मासुर की कहानी सुनी होगी ना? भस्मासुरः अस्ति, सः यस्य शिरसि हस्तं स्थापयति, यस्य मस्तके हस्तं स्थापयति, सः भस्म भवति, भस्मीभूतः भवति। श्रुतवन्तः? एषः अपि भूतासुरः अस्ति, यस्य वाक्ये येन वाक्येन सह युक्तः भवति, यस्य वाक्यस्य अन्ते भवति, तत् वाक्यं भूतकालिकं भवति। तद् वाक्यं भूतकालिकं भवति। तर्हि गुरुकुलानि भवन्ति, गुरुकुल होते हैं, किन्तु यदि स्म स्थापयामि तर्हि गुरुकुलानि भवन्ति स्म, गुरुकुल होते थे, होते हैं, होते थे। तो भूतकाले परिवर्तयति। एतावत् पर्यन्तं सर्वं स्पष्टम्? आम्। एतेषां सर्वेषां स्थाने एतेषाम् इति किं किं प्रातिपदिकं, कः शब्दः, का विभक्तिः, एतस्य पदस्य परिचयं कः वदति? एतत् शब्दस्य षष्ठी षष्ठी विभक्ति बहुवचनं। सुन्दरं, स्त्रीलिङ्गे षष्ठी विभक्ति बहुवचनं। सत्यं खलु?
आम् स्त्रीलिंगे स्त्रीलिंगे नहीं एतत् शब्दस्य हाँ सकारान्त एतद् शब्दः दकारात् हाँ। शब्दस्य पुल्लिङ्गे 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 तथा बहुवचने च नपुंसकलिङ्गे एतयोः एतेषां पुल्लिङ्गं तथा च नपुंसकलिङ्गम् हाँ पुल्लिंग तथा नपुंसकलिंग षष्ठी बहुवचन एतदपि वक्तव्यम् अथवा अन्यथा ज्ञानं न भवति पुल्लिंगम स्त्रीलिंगम नपुंसकलिंग यदि वदामः तदा एव ज्ञानं भवति अत्र पुल्लिंग अस्ति अथवा स्त्रीलिंग इति पश्यामः पूर्ववाक्यं पश्यामः महाविद्यालयाः विश्वविद्यालयाः तस्मात् पूर्वमस्ति विद्यालयाः इति पुल्लिंग शब्दः एतेषां स्थाने अतः एते पुल्लिंग शब्दाः सन्ति तर्हि अत्र यः प्रयोगः अस्ति सः पुल्लिङ्गे अथवा नपुंसकलिङ्गे पुल्लिङ्गे पुल्लिङ्गे एतेषाम् इति सर्वनाम शब्दस्य प्रयोगः अस्ति तर्हि पूर्ववाक्यं वयं पश्यामः तत्र कस्य लिङ्गस्य प्रयोगः अस्ति एतेषां जो आया है सर्वेषां जो आया वो किसके लिए आया है वस्तुतः विद्यालयाः महाविद्यालयाः विश्वविद्यालयाः एतेषां स्थाने एतेषां सर्वेषां स्थाने तो इनके लिए आया और इन शब्दों का लिंग है पुल्लिंगम अतः एतेषां षष्ठी विभक्ति बहुवचनम किंतु एतद् शब्दस्य पुल्लिंगे सर्वेषाम् इति षष्ठी विभक्ति बहुवचनम किंतु सर्वनाम शब्द अस्ति तस्य पुल्लिंगे एवं निश्चयः आवश्यकः ये भी चीजें आपको ध्यान में रखनी है दक्षता वर्ग अस्ति खलु हाँ तो इन बारे में दक्षता प्राप्त करनी है जागरूकता रखनी है और निश्चयात्मक होनी चाहिए स्थिर होनी चाहिए अस्तु अग्रे चलामः घने अरण्ये गुरुकुलानि सन्ति किन्तु कुत्र आसन् कीदृशी गुरुकुलानि आसन् कथं तेषां व्यवस्था आसीत् तस्य विषये अधुना किञ्चित् पठामः घने अरण्ये सुरम्ये नदीतीरे जनशून्यासु पर्वतगुहासु च ऋषयः निवसन्ति स्म घने अरण्ये घनघोर अरण्यं गहनम अरण्यम गहने अरण्ये अरण्यम इति विशेष्यम अस्ति घनम इति विशेषणम विशेष्य और विशेषण की समानता रहती हमेशा विभक्ति में वचन में और लिंग में तीनों जगह वो समान चलेंगे तो घने अरण्ये सुरम्ये नदी तीरे कीदृशे अरण्ये घने अरण्ये घने अरण्ये कीदृशे नदी तीरे सुरम्ये नदी तीरे हाँ आप पूछने के लिए ऐसा भी पूछ सकते हैं कस्मिन अरण्ये कस्मिन नदी तीरे किंतु कस्मिन से भी ज्यादा जो है कीदृशे इति शब्दः अधिकः उचितः कीदृशे अथवा कीदृश्यां कीदृश्योः कीदृशीषु कीदृशीषु पर्वतगुहासु जनशून्यासु इत्युक्ते किम् जनविरहित जन शून्यम् अस्ति यत्र जनाः न निवसन्ति जनाः शून्याः यत्र तादृश जनरहितासु जहां पर सामान्य लोग जो है नहीं रहते हैं तादृशी पर्वत गुहासु च निवसन्ति स्म निवासं कुर्वन्ति स्म तत्र के निवसन्ति स्म तत्र ऋषयः निवसन्ति स्म स्म इति शब्दं वयं किञ्चित् पार्श्वे स्थापयामः अत्र क्रियापदं किम् अस्ति निवसन्ति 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 वदामः अथवा स्म शब्देन सहितं वदामः तर्हि निवसन्ति स्म निवसन्ति स्म के निवसन्ति स्म ऋषयः निवसन्ति स्म ऋषयः निवसन्ति स्म ऋषयः कुत्र कुत्र निवसन्ति स्म इति न पृच्छामि तीनों उत्तर एक साथ नहीं चाहिए मुझे अतः एकम एकम उत्तरम वदामः ऋषयः अरण्ये निवसन्ति स्म ऋषयः कुत्र निवसन्ति स्म सुंदर ऋषयः
ऋषयः अरण्ये निवसन्ति स्म। ऋषयः कीदृशे अरण्ये निवसन्ति स्म? ये प्रश्न की जो शैली मैं आपको बता रहा हूँ, थोड़ा ध्यान से सुनिएगा, अच्छे से अभ्यास कीजिएगा। प्रथमं क्रियापद। घने अरण्ये निवसन्ति स्म। हाँ, सुंदर। ऋषयः घने अरण्ये निवसन्ति स्म। इतोपि ऋषयः कुत्र निवसन्ति स्म? ऋषयः नदीतीरे निवसन्ति स्म। ऋषयः कुत्र निवसन्ति स्म? निवसन्ति। ऋषयः नदीतीरे निवसन्ति स्म। नदीतीरे निवसन्ति स्म। ऋषयः कीदृशे नदीतीरे निवसन्ति स्म? ऋषयः सुरम्ये नदीतीरे निवसन्ति ऋषयः स्म। सुरम्ये नदीतीरे निवसन्ति स्म। तर्हि तृतीयः प्रश्नः भवति गुहासु। सप्तमी विभक्ति अस्ति, बहुवचनं स्त्रीलिङ्गे। तर्हि प्रश्नः अपि ऋषयः कासु निवसन्ति स्म? ऋषयः जनशून्यासु पर्वतगुहासु निवसन्ति स्म। ऋषयः पर्वतगुहासु, ऋषयः पर्वतगुहासु निवसन्ति स्म। मेरी आवाज सभी स्पष्ट सुन पा रहे हैं ना? मैं सबसे बुलवा रहा हूं ताकि आप सबका भी अभ्यास हो, किंतु परस्परम ध्वनि ही क्लेशः न भवति ध्वनि कारणेन। हाँ, अस्तु। न महोदय, श्रूयते। ऋषयः कीदृशेषु पर्वतगुहासु निवसन्ति स्म? ऋषयः जनशून्यासु पर्वतगुहासु च निवसन्ति स्म। ऋषयः जनशून्यासु पर्वतगुहासु निवसन्ति स्म। अस्तु, अधुना त्रीणि अपि स्थानानि एकत्रीकृत्य वदामि। अहं पृच्छामि, ऋषयः कुत्र कुत्र निवसन्ति स्म? ऋषयः पर्वतगुहासु च निवसन्ति स्म। ऋषयः घने अरण्ये सुरम्ये नदीतीरे जनशून्यासु पर्वतगुहासु च निवसन्ति स्म। इस वाक्य को मैंने ऋषयः पहले लाया था, आप ऋषय को यथाक्रम नहीं बोल सके। घने अरण्ये सुरम्ये नदी तीरे जनशून्यासु पर्वत गुहासु च के निवसन्ति स्म? घने अरण्ये जनशून्यासु पर्वतगुहासु च ऋषयः निवसन्ति स्म। ऋषयः निवसन्ति स्म। तेषां निवासस्थानं, तेषां निवासस्थानम् आश्रमः इति नाम्ना प्रसिद्धम् आसीत्। तेषां निवासस्थानं केन नाम्ना प्रसिद्धम् आसीत्? तेषां निवासस्थानं प्रसिद्धम् आसीत्। अत्र वाक्येऽपि प्रत्येकं वाक्येऽपि प्रतिपदम प्रश्नः भवति। जैसे पीछे हमने प्रत्येक शब्द को लेकर के प्रश्न किया था, वैसा ही प्रश्न यहाँ पर भी हो सकता है, किंतु विस्तार भयात् अहं तत् न करोमि। अग्रे यत्र आवश्यकं भवति तत्र तत्र अहं प्रतिपदं प्रश्नं करोमि। किंतु भवन्तः स्मरन्तु, एवं प्रश्नः भवति प्रत्येकं वाक्ये प्रतिपदं प्रश्नः आवश्यकः, प्रश्नस्य अभ्यासः आवश्यकः। तेषां निवासस्थानं, तेषाम् इत्युक्ते केषां निवासस्थानः? ऋषयः सन्ति, तेषां निवासस्थानं, ऋषीणां निवासस्थानम् आश्रमः इति नाम्ना प्रसिद्धम् आसीत्। सुन्दर। तेषु आश्रमेषु, तेषाम् इति का विभक्तिः? किं प्रातिपदिकम्? सुन्दरं, षष्ठी बहुवचनं। किं प्रातिपदिकं? पुल्लिंग षष्ठी। ऋषि शब्दः पुल्लिंगे अस्ति, अतः ऋषि कृते तेषाम् इति शब्दः पुल्लिंगे, षष्ठी विभक्ति बहुवचनं। सुन्दरम्।
तदिति प्रातिपदिकं सर्वनाम। हाँ, तर्हि तेषु आश्रमेषु, तेषु इति का विभक्तिः? सप्तमी सप्तमी बहुवचन आश्रमेषु का विभक्तिः? सप्तमी बहुवचन सप्तमी बहुवचन। सुन, तेषु आश्रमेषु गुरुकुलानि अपि प्रचलन्ति स्म। तेषु आश्रमेषु ऋषयः निवासं कुर्वन्ति स्म। तेषु आश्रमेषु गुरुकुलानि अपि चलन्ति स्म, प्रचलन्ति स्म। प्रचलन्ति स्म इति भूतकालस्य वाक्यं। तत्र मन्त्रद्रष्टारः ऋषयः आचार्याः च भवन्ति स्म। तत्र, तत्र इत्युक्ते आश्रमेषु गुरुकुलेषु, तत्र गुरुकुलेषु मन्त्रद्रष्टारः ऋषयः, मन्त्रद्रष्टारः ऋषयः आचार्याः च भवन्ति स्म। मन्त्रद्रष्टारः, अत्र प्रातिपदिकम् अस्ति। किम् अस्ति मन्त्रद्रष्टारः इति प्रातिपदिकं स्मरन्ति वा? मंत्रद्रष्टृ मंत्रद्रष्टृ, मंत्र को दर्शन करने वाले। अच्छा, मंत्रद्रष्टा का मतलब क्या होता है? जानने वाला, कुछ जानने वाला। वेद वगैरह शास्त्रों में जो बातें बताई है वो मंत्र रूप में कही गई है। वेद शास्त्रेषु ये उपदेशाः सन्ति, ये निर्देशाः सन्ति, ते सर्वे मंत्र रूपेण सन्ति। मंत्र इत्युक्ते बहु संक्षेपेण किंतु गूढ़रीत्या सन्ति। तेषां मंत्राणां दर्शनं केवलं भौतिक नेत्राभ्यां न संभवति। भौतिक नेत्राभ्यां तान् शब्दान् वयं पठितुं शक्नुमः। मंत्र से ये भावाः सन्ति, ये उपदेशाः सन्ति, ये दिशा निर्देशाः सन्ति, तान् अवगन्तुं तादृशी मेधा बुद्धिः, प्रज्ञा बुद्धिः, ऋतंभरा बुद्धिः आवश्यकी भवति। उन मंत्रों को समझने के लिए वैसी मेधा, वैसी प्रज्ञा और वैसी ऋतंभरा बुद्धि की आवश्यकता होती है। उस स्तर की बुद्धि होनी चाहिए। और प्रत्येक व्यक्ति मंत्रों के शब्दों को तो पढ़ सकता है, इन शब्दों के अंदर जो गूढ़ है, कोड वर्डिंग है, उसको पढ़ने के लिए उस लेवल का चिंतन चाहिए, उस लेवल का मनन चाहिए। मन, चिंतन, मनन, तो श्रवण, मनन, निदिध्यासन, निश्चय और तस्मात् अनंतरम साक्षात्कार। उन मंत्रों का जो इसने साक्षात्कार किया है उनको कहते हैं मंत्र दृष्टा। हम गायत्री मंत्र पढ़ लेते ओम भूर्भुवः स्वः, लेकिन उसमें क्या लिखा है हम इतना सामान्य अर्थ भी रट लेते कि इसमें मंत्र में भगवान से बुद्धि की प्रार्थना की है, हे भगवान हमारी बुद्धियों को अच्छे मार्ग पर चलाओ। इतना हमने सुना और समझ लिया। ये सामान्य शब्दार्थ है या भावार्थ है, किंतु इसके जो गूढ़ रहस्य है और जो बहुत सारी बातें हैं उनको जिन्होंने साक्षात्कार किया है उनको कहते हैं मंत्र दृष्टा ऋषि। वेदों में साइंस है, विज्ञान है, हम कहते तो हैं लेकिन हम शब्द रूप से कहते हैं, शाब्दिक रूप से, किंतु जिन्होंने इसका आविष्कार किया, प्रयोग करके उनको साक्षात्कार किया, व्यवहार में लाया। विमान शास्त्र प्राचीन काल में था, आज भी आयुर्वेद तो प्रत्यक्ष है हमारे लिए। आयुर्वेद में ऐसी बहुत सारी विद्याएं हैं जो आज के विज्ञान के लिए अभी भी चमत्कार से कम नहीं है। ऐसे ही युद्ध विद्या में बहुत सारे अस्त्र शस्त्र होते थे। आज हम मिसाइल देखते इसलिए हमें लगता कि मिसाइल है, लेकिन पहले वरुणास्त्र होता था, आग्नेयास्त्र होता था, पाशुपातास्त्र होता था। इतने भयंकर अस्त्र शस्त्र होते थे। आज भी बहुत सारी चीजें नष्ट होने के बाद भी कुतुब मीनार के आगे एक लोह स्तंभ है, दिल्ली का लोह स्तंभ। आज उच्च क्वालिटी का जो लोहा बना हुआ है उसको भी जंग लग जाता है, नष्ट हो जाता है ना, केमिकल प्रोसेस से तैयार, लेकिन उस लोहे को इतने वर्षों बाद भी आज भी जंग नहीं लगा है। तो क्या बिना साइंस के संभव है? नहीं है ना। तो ये सारा साइंस, इनको जिसने साक्षात किया था और प्रयोग में लाया था, उन ऋषियों को कहते हैं मंत्र दृष्टा ऋषि। बाकी सब मंत्रों के अध्येता होते हैं, मंत्रों के उपदेष्टा होते हैं, पर वो ऋषि मंत्रों के साक्षात्कर्ता होते थे। तो मंत्र दृष्टारः ऋषयः तत्र निवसन्ति स्म, आचार्याः तेषु आश्रमेषु तेषु गुरुकुलेषु निवसन्ति स्म, आचार्याः भवन्ति स्म।
तेषु आश्रमे ये ऋषयः भवन्ति स्म तेषु ऋषीणामपि विविधस्तराः भवन्ति ज्ञानस्य आधारेण। तेषु कश्चन मंत्रद्रष्टारः ये ऋषयः सन्ति तेषु कश्चन ऋषिः भवति स्म। ऋषिः इत्युक्ते ऋषित्वं सामान्य। कश्चन ऋषिः भवति स्म, कश्चन महर्षिः महर्षिः भवति स्म, कश्चन ब्रह्म साक्षात्कारं करोति ब्रह्मर्षिः, कश्चन ऋषिः भवति, कश्चन महर्षिः भवति, कश्चन ब्रह्मर्षिः भवति। तर्हि तेषु ऋषिषु अथवा तेषु ऋषि आचार्येषु कश्चन ऋषिः भवति स्म, कश्चन महर्षिः भवति स्म, कश्चन च ब्रह्मर्षिः भवति स्म, कश्चन राजर्षिः अपि भवति स्म। एतेषु ये ऋषयः सन्ति एतेषु ऋषिषु भिन्न भिन्न स्तराः तेषां ज्ञानदृष्ट्या तेषां विविधस्तराः भवन्ति स्म। ते न केवलं ते ऋषयः ब्रह्मर्षयः महर्षयः न केवलम् आचार्याः केवलं एकस्य गुरुकुलस्य द्वयोः गुरुकुलयोः अथवा सर्वेषां गुरुकुलानां केवलम् आचार्याः न भवन्ति स्म। शिक्षकाः उपदेशकाः उपाध्यायभूताः न भवन्ति स्म, अध्यापकाः एव न भवन्ति स्म। ते न केवलम् आचार्याः अपितु समाजस्य उन्नायकाः भवन्ति स्म। समाजस्य उन्नतिः कथं भवति तद्विषये चिन्तकाः तद्विषये प्रयासरताः अपि भवन्ति स्म। अहं शिक्षकः अस्मि, अध्यापनं शिक्षणं मम कार्यम्। अहम् अध्यापकः अस्मि, केवलं पाठनं मम कार्यम्, अन्यत् समाजे किमपि भवतु मम दायित्वं नास्ति। एतादृशः व्यवहारः तेषां न आसीत्। ते अध्यापनकाले अध्यापयन्ति, पाठनकाले पाठयन्ति, शिक्षणसमये शिक्षयन्ति, किन्तु अनन्तरं समाजस्य विकासः, समाजस्य प्रगतिः, समाजस्य उन्नतिः कथं भवतु इति विषये अपि प्रयत्नरताः भवन्ति स्म। अतः अपितु ते समाजस्य उन्नायकाः, उन्नायक इत्युक्ते उन्नतिं कारयति सः, उन्नायकाः भवन्ति स्म। समाजस्य उन्नायकाः इतोपि संस्कारकाः, समाजे संस्कारस्य व्यवस्था कथं भवतु इति विषये अपि ते चिन्तनशीला व्यवहारशीलाः भवन्ति स्म। अभवन् इति कः लकारः किं क्रियापदं का कः पुरुषः किं वदति, कः वदति? लङ् लकारः। कः कश्चन वदतु, नाम वदतु, अहं वदामि। अहं रेखा वदामि। श्वेता महोदया वदतु। प्रथम पुरुष बहुवचनं भूतकालः लङ् लकारः। हाँ, कः धातुः? रेखा महोदया वदतु। भूधातु। भूधातुः लङ् लकारः प्रथम पुरुष बहुवचनं। हाँ, उन्नति महोदया एतस्य रूपाणि वदति वा? एकवचनं, द्विवचनं, बहुवचनं प्रथम पुरुषे? अभवत्, अभवताम्, अभवन्। सुन्दरं, बहु उत्तमम्। अग्रे चलामः। एते समाजस्य उन्नायकाः आसन्, समाजस्य संस्कारकाः अपि आसन्। अस्तु, अग्रे पश्यामः। ब्रह्मर्षिः कः भवति अथवा कः आसीत्, महर्षिः कः आसीत् इति किञ्चित् उदाहरणरूपेण पश्यामः। वसिष्ठः विश्वामित्रः च प्रसिद्धौ ब्रह्मर्षि आस्ताम्। कः कः कौ ब्रह्मर्षि आस्ताम्? अत्र द्वौ ब्रह्मर्षि आस्ताम्। एकम् एकं कृत्वा वाक्यं वदामि। तेषु वसिष्ठः ब्रह्मर्षिः आसीत्। वसिष्ठः एकवचनं, ब्रह्मर्षिः एकवचनं, आसीत् एकवचनं। तेषु वसिष्ठः ब्रह्मर्षिः आसीत्। तेषु
विश्वामित्रः च, एक वाक्य पहले बोला है इसलिए दूसरे में च आवश्यक है। तेषु विश्वामित्रः च ब्रह्मर्षिः आसीत्। वसिष्ठः विश्वामित्रः च ब्रह्मर्षि आस्ताम। प्रत्येकम वाक्यम ऊपर भी जैसे आया था, घने अरण्ये सुरम्ये नदी तीरे जनशून्यासु पर्वत गुहासु च ऋषिः निवसति स्म। ऋषि निवसतः स्म, ऋषयः निवसन्ति स्म। प्रत्येकम वाक्य से एक वचनम द्विवचनम बहुवचनम इति परिवर्तनम अपि मनसि भवतु प्रचलतु। जिस किसी वाक्य को लेके एक वचन द्विवचन बहुवचन कन्वर्ट करना, ये भी आपको सीखना है, अभ्यास में रखना है। अस्तु अग्रे चलामः। वाल्मीकिः वेदव्यासः च महर्षि आस्ताम्। कौ महर्षि आस्ताम्? वाल्मीकिः वेदव्यासः च महर्षि आस्ताम्। सुंदरम्। एक वचनेन यदि वाक्यं वदामः तर्हि एतस्य वाक्यस्य वाक्यद्वयं कुर्मः। कः प्रयत्नं करोति? वाल्मीकिः महर्षि आसीत्। महर्षि आसीत्। नाम वदतु। कामाक्षी महोदया, जयश्री दवे, जयश्री दवे, जयश्री महोदया, भवती प्रयत्नं करोति वा? अहं वदामि। रमेश महोदय वदतु। वाल्मीकिः महर्षि आसीत्। सुंदरम। वेदव्यासः महर्षि आसीत्। सुंदरम। वाल्मीकिः महर्षिः आसीत्। वेदव्यासः च महर्षिः आसीत्। क्योंकि हम दो वाक्य बोल रहे तो दूसरे वाक्य में च लगाना है। वाल्मीकिः महर्षिः आसीत् और महर्षिः आसीत्। वेदव्यासः च महर्षिः आसीत्। वाल्मीकिः वेदव्यासः च महर्षि आस्ताम्। उत्तरम्। तौ इत्युक्ते वाल्मीकिः वेदव्यासः, वाल्मीकि वेदव्यासौ द्विवचनं। वाल्मीकि वेदव्यासौ तौ भारतस्य प्राचीनतमौ प्रसिद्धौ कवि अपि आस्ताम्। महर्षि आस्ताम्, कवि अपि आस्ताम्। अनयोः इति एतस्य शब्दस्य विभक्तिः अस्ति षष्ठी द्विवचनं। पर्यायवाची शब्द अस्ति एतयोः। आगे आपको एक नया क्रिया शब्द पढ़ने को मिलेगा, सर्वनाम शब्द इदम। इदम शब्दस्य पुल्लिंगे षष्ठी द्विवचनम अथवा सप्तमी द्विवचनम, तत्र अनयोः इति रूपम भवति। इसको नोट कर लीजिए। 6/2 अनयोः, इन दोनों में, एतयोः वाल्मीकिः आदि कविः आसीत्। कः आदि कविः आसीत्? वाल्मीकिः। आदि इत्युक्ते प्रथमः। आदि इत्युक्ते प्रथमः, सर्वप्रथमः कवि। लोककाव्यं सर्वप्रथमं रचितवान् वाल्मीकिः। महर्षिः वाल्मीकिः प्रथमं लोककाव्यं रचितवान्। सः आदिकाव्यं रामायणं रचितवान्। सः किं रचितवान्? सः रामायणं रचितवान्। सः शब्दस्य प्रातिपदिकं किं, का विभक्तिः, कः, किं लिङ्गं, कः प्रयोगः अथवा एतादृशं चिन्तनं निरन्तरम् आवश्यकम्। आदिकाव्यं किं लिङ्गं, रामायणं किं लिङ्गं। रामायणम् इति विशेष्यम्, आदिकाव्यम् इति विशेषणं, विशेष्य विशेषण इति चिन्तनम्। अत्र आदिकाव्यं रामायणम्, अत्र का विभक्तिः, किं लिङ्गं?
सर्वप्रथमं शब्दस्य लिङ्गं वदन्तु। किं लिङ्गं? पुल्लिङ्ग, स्त्रीलिङ्ग, नपुंसकलिङ्ग? नपुंसकलिङ्गम्। नपुंसकलिङ्गं अस्ति उत्तरं। द्वितीया विभक्ति। का उत्तर द्वितीया लिंग है? विभक्ति। एकवचनं। हाँ, रचितवान, किम रचितवान? आदि काव्यम रामायणम, अतः द्वितीया विभक्ति। प्रथमा विभक्ति नास्ति, नपुंसकलिंगम अस्ति किंतु विभक्ति द्वितीया अस्तु। अग्रे चलामः। वस्तुतः, वस्तुतः इत्युक्ते वास्तविक रूपेण, वस्तुतः भारतीय शिक्षण परंपरायाः किंचित् वैशिष्ट्यम् अस्ति। यद्यपि समाजे सर्वत्र शिक्षण व्यवस्था अस्ति एव, कुत्रचित् आधुनिकी शिक्षण व्यवस्था अस्ति, कुत्रचित् प्राचीन कालिकी शिक्षण व्यवस्था अस्ति, कुत्रचित् उत्तमा शिक्षण व्यवस्था अस्ति, कुत्रचित् सामान्या शिक्षण व्यवस्था अस्ति, कुत्रचित् विद्यालये शिक्षणं भवति, कुत्रचित् गृहे भवति, कुत्रचित् वने अपि, जंगल में भी पशु पक्षी भी अपने बच्चों को कुछ न कुछ सिखाते हैं। शिक्षणं सर्वत्र भवति, किंतु उन्नतम शिक्षणं, प्रगतम शिक्षणं, व्यावहारिकम शिक्षणं कथम भवति? मनुष्य को या प्राणी को सामाजिक बनाने के लिए, उस समाज में व्यवहार के योग्य बने, उसके लिए जो शिक्षण चाहिए उसकी व्यवस्था सबके पास नहीं होती। जंगल में जो व्यक्ति रहता है, आदिवासी मानव, वो भी खाना खाता है ना, उसको भी कोई ना कोई सिखाते हैं ना। हाँ, लेकिन खाने की पद्धति उनकी और हमारी बहुत अलग होती। वो कैसे शिकार करता है, कैसे प्राप्त करता है, कैसे खाता, वो हमारे साथ मैच नहीं कर सकता। लेकिन क्या हम ये कह सकते कि उनको शिक्षण नहीं मिला है? नहीं कह सकते। बिना सिखाए आदि मानव भी नहीं सीख सकता। उनको सिखाते, लेकिन उनको सिखाने वाले उस ढंग से सिखाते हैं जो हमें नहीं सिखाया गया। हम सीखते हैं, वो उस तरह से सीखते हैं कि हम वर्तमान समाज में बैठ सकते हैं, मैच कर सकते हैं। तो शिक्षण वो भी प्राप्त करते हैं, किंतु वास्तविक जो शिक्षण व्यवस्था होती है, वस्तुतः भारतीय शिक्षण परंपरायाः किंचित वैशिष्ट्यम अस्ति। प्राचीन कालस्य शिक्षण व्यवस्था आधुनिक कालस्य भिन्ना, किंतु का भिन्नता अस्ति, कः भेदः अस्ति? तर्हि भारतीय शिक्षण व्यवस्थायाः किंचित वैशिष्ट्यम अस्ति। आधुनिक शिक्षण व्यवस्था केवलं विद्यालये भवति इति सामान्यं चिन्तनं, किन्तु भारतीय शिक्षण व्यवस्था कथं भवति? शिशुः उकारान्त पुल्लिंग शब्दः, यदा पाठं पठामः, उपरि वाक्यानि वयं पठितवन्तः, तत्र इकारान्तः पुल्लिंगः कवि शब्दः, इकारान्तः पुल्लिंगः ऋषि शब्दः, इकारान्तः पुल्लिंगः महर्षिः ब्रह्मर्षिः इति शब्दः, ऋकारान्तः द्रष्टृ शब्दः अथवा मंत्र द्रष्टृ इति शब्दः, प्रथमा विभक्ति बहुवचनम इति ज्ञानम भवति न वा? ये ध्यान में रख रहे हैं कि नहीं रख रहे? एतदपि आवश्यकं पाठ्यबिन्दुः अस्ति इति। शिशुः मातृगर्भे, मातुः गर्भे यदा भवति, शिशुः मातृगर्भे स्थितः यदा सः तत्र स्थितः भवति, संवर्धन कालतः यदा आरभ्य तस्य गर्भस्य शिशोः संवर्धनं भवति, विकासः भवति, प्रगतिः उन्नतिः भवति गर्भे एव। ततः एव संवर्धन कालतः एव शिक्षां प्राप्नोति। वयं किं चिन्तयामः? यदा बालकः 3 वर्षीय भवति, प्ले मध्ये गच्छति, यूकेजी एलकेजी मध्ये गच्छति, तदा तस्य शिक्षणम् आरब्धं भवति। तथा नास्ति। वयं चिन्तयामः प्रथमा कक्षायां, द्वितीय तृतीय कक्षायां गच्छति, विद्यालये गच्छति, तदा एव बालकस्य शिक्षणं प्रारम्भं भवति। तथा भारतीय शिक्षण व्यवस्था न चिन्तयति। भारतीय शिक्षण व्यवस्था किं चिन्तयति? मातुः गर्भे स्थितः भवति शिशुः, तदा आरभ्य तस्य निर्माणं भवति, तस्य शिक्षणस्य आरम्भः भवति। सः तदा आरभ्य एव शिक्षां प्राप्नोति। माता यथा करोति सः तथैव अनुभवति, माता यथा वदति तथा सः शृणोति, शिक्षणं प्राप्नोति। माता यथा खादति पिबति, यथा यथा सा व्यवहारं करोति, तस्याः शिशुः तादृशः एव भवति, तादृशम् एव शिक्षणं सः प्राप्नोति। माता यादृंशी चलचित्राणि, वीडियो फिल्म्स अथवा धारावाहिक सीरियल्स इत्यादिकं पश्यति, तत्सर्वमपि शिक्षणमाध्यमेन, चिन्तनमाध्यमेन शिशोः निर्माणे भूमिकां वहति। अतः माता तस्य प्रथमः गुरुः भवति।
सः शिशुः प्रथमां शिक्षां कुतः प्राप्नोति? मातुः सकाशात्, मातुः समीपात् प्राप्नोति। अतः आचार्यः प्रथमः गुरुः नास्ति, पिता प्रथमः गुरुः नास्ति, माता तस्य शिशोः प्रथमः गुरुः भवति। गुरुः इति उकारान्तः पुल्लिङ्गः प्रथमा एकवचनम् इत्यपि स्मरणे भवतु। गुरुः, गुरु, गुरवः। माता प्रथमः गुरुः भवति, माता पिता च द्वौ गुरु भवतः। माता पिता आचार्यः च तस्य गुरवः भवन्ति। गुरुः, गुरु, गुरवः। एवं अभ्यासेन वाक्य निर्माणमपि आवश्यकम्। जन्म अनन्तरं मातुः गर्भे अस्ति तदा तस्य शिशोः गुरुः माता। जन्म अनन्तरं, जन्मानन्तरं पिता, अन्ये च ज्येष्ठः, तस्य ज्येष्ठ भ्राता अस्ति, तस्य ज्येष्ठा भगिनी अस्ति, परिवारे अन्येपि सदस्याः सन्ति, मातृश्वसा अस्ति, पितृश्वसा अस्ति। मातृश्वसा मतलब मौसी, मौसी या मौसा। पितृश्वसा बुआ, आत्या, खोई, अथवा तस्याः पतिः अपि। अन्ये जनाः मातुलः, मातुलानी, मामा, मामी, पितृव्यः, पितृव्या, चाचा, चाची, मातामही, मातामहः, नानी, नाना, पितामहः, पितामही, दादा, दादी। एते सर्वे अनन्तरं तस्य गुरवः भवन्ति। कस्माद् अनन्तरं? जन्मानन्तरं। जन्म के बाद में ये सबके गुरु होते हैं, उस समय ये नहीं सिखा सकते। आचार्यः तो अनन्तरमेव आगच्छति, किन्तु प्रथमः गुरुः माता। एवं शिशुः बाल्यकाले गृहे एव प्राथमिकीं शिक्षां प्राप्नोति। शिशुः प्राथमिकीं शिक्षां गृहे एव प्राप्नोति। वयं प्राथमिकविद्यालयम् इति अनन्तरं वदामः, किन्तु अनन्तरं प्राथमिकशिक्षणं न भवति, तद् अग्रिमशिक्षणमस्ति। प्राथमिकशिक्षणं मातुः गर्भे भवति, अपरं शिक्षणं परिवारे भवति। पिता अन्ये च ज्येष्ठाः शिक्षयन्ति, तदपि तस्य शिक्षणमेव। यथा समयं विद्यालये गमनात् पूर्वं यथा समयं तस्य उपनयन संस्कारः भवति। यदा सः गुरुकुले प्रवेशम् अर्हति, गुरुकुलं गन्तुम् उद्यतः भवति, तर्हि सर्वप्रथमं तस्य उपनयन संस्कारः भवति, यज्ञोपवीत संस्कारः भवति, जनेऊ इति संस्कारः भवति, जानवा जनेऊ इति वदन्ति, सत्यं? हाँ, उपनयनानन्तरम् उपनयन संस्कारः भवति, तस्मात् अनन्तरम् एव वटुः गुरुकुले प्रवेशम् अर्हति, गुरुकुले प्रवेशयोग्यः भवति। अन्यथा गुरुकुले तस्य विद्यारम्भः न भवति। यदि जनेऊ धारणं नास्ति, जनेऊ इति सर्टिफिकेट अस्ति, लाइसेंस अस्ति विद्याध्ययनस्य निमित्ते, वेदाध्ययनस्य निमित्ते, जनेऊ अनन्तरमेव सः नियमान् पालयति। अहम् अधुना छात्रः अस्मि, वटुः अस्मि, ब्रह्मचारी अस्मि, गुरुकुलस्य शिष्यः अस्मि इति तस्य पात्रता, योग्यता भवति। अतः मम कृते केचन नियमाः सन्ति, तान् नियमान् अहं पालयिष्यामि, तेषां नियमानां पालनं करिष्यामि, तदा तस्य गुरुकुले प्रवेशः भवति। उपनयन इति संस्कारः भवति, अनन्तरं वेदारम्भ इति संस्कारः भवति, तदा तस्य अध्ययनस्य आरम्भः भवति। ते च ऋषयः, ते च वटवः ऋषीणां मार्गदर्शने। गुरुकुले केवलं शास्त्राणां संस्कृतस्य एव अध्ययनम् इति न, ते च वटवः ऋषीणां मार्गदर्शनेन स्वस्वविषये निष्णाताः भवन्ति। केचन दर्शनशास्त्रे पारङ्गताः भवन्ति, केचन आयुर्वेदशास्त्रे, केचन भिन्न भिन्न तकनीकी शास्त्रेषु, शस्त्रविद्या, सङ्गीतविद्या, एतादृश वास्तुशास्त्रं, ज्योतिषं, भिन्न भिन्न बहुविधाः विद्याः सन्ति। ते सर्वे स्व स्व विषये निष्णाताः, निष्णाताः इत्युक्ते निपुणाः, पारङ्गताः, स्पेशलिस्ट् इति वयं वक्तुं शक्नुमः भवन्ति। तर्हि अद्य वयम् अत्र पर्यन्तम् एव पाठं स्थापयामः। गृहं गत्वा एकवारं पुनः अभ्यासं कुर्वन्तु। एतस्य पाठस्य अभ्यासं कृत्वा अग्रे वयं चलिष्यामः।
अत्र किमपि अवगतं नास्ति, कापि स्पष्टता नास्ति, तर्हि भवन्तः वक्तुं शक्नुवन्ति। आगामी वर्गे वयम् एतस्य चर्चां कुर्मः। इस पाठ को सभी छात्रों को एक बार अच्छे से बोल करके पढ़ना है, अच्छे से बोल करके अभ्यास करना है। अत्र प्रातिपदिकं किमस्ति, विभक्तिः का अस्ति, मूलरूपेण अजन्त पुल्लिंग शब्दाः के सन्ति इति अत्र अभ्यासः बहु आवश्यकः, महत्वपूर्णः। गुरु शब्दः, तर्हि प्रातिपदिकं गुरु, प्रथमा विभक्तिः गुरुः, गुरु, गुरवः। तर्हि गुरु शब्दस्य प्रयोगं कृत्वा पाठे वाक्यम् अस्ति तद् अस्ति एव, तस्मात् भिन्नम् एकं नूतनं वाक्यमपि वयं रचयितुं शक्नुमः। तर्हि द्रोणाचार्यः पाण्डवानां गुरुः आसीत्। वाल्मीकिः, महर्षिः वाल्मीकिः, महर्षिः वसिष्ठः च श्रीरामस्य गुरु आस्ताम्, अथवा मम गुरवः के सन्ति। एवं गुरु शब्दस्य प्रयोगं कृत्वा भिन्न भिन्नानि वाक्यानि रचनीयानि, वाक्य निर्माणं करणीयम्। एतादृशः अभ्यासः अपि अस्माभिः करणीयः। कर्तुं भवान् अस्माकं गुरुः अस्ति। धन्यवादः। अहं गुरुः अस्मि, किन्तु इतोपि गुरु कौ स्तः, गुरवः के सन्ति इत्यपि अत्र आवश्यकम्। धन्यवादः। अतः एतेषामपि वयम् अभ्यासं करवाम। दक्षता अभ्यासक्रमः अवगमने आगच्छति खलु, बोधः भवति खलु, समझ में आने लगा ना दक्षता पाठ्यक्रम? आम्। अवगमने क्लेशः तु नास्ति? सम्यक् अस्ति। तर्हि वयं शनैः शनैः एवं प्रयत्नं कुर्मः, अवगच्छामः। शान्तिमन्त्रं वदामः, वर्गस्य सम्पन्नतां कुर्मः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। सर्वेभ्यो नमः। सभी को सादर नमस्ते। नमस्कार सर, धन्यवादः। स्वागतम। नमो नमः। शुभ रात्रि। शुभ महोदय, हाँ महोदय, स्वागतम। श्वेता महोदय। लुङ् लकार इत्युक्ते लोट् लकार एव अस्ति वा? न, लुङ् लकार इत्युक्ते भूतकाले भवति, किन्तु कुत्रचित् आज्ञार्थे प्रयोगः भवति। यथा मा शब्दः अस्ति, भूतकाले आज्ञार्थः। भूतकाले अत्र मा इति शब्दस्य प्रयोगः भवति, तर्हि आज्ञार्थे अस्ति। स्वाध्यायात् इति त अस्ति, तस्य स्थाने न इति भवति। न इति सन्धि नियमेन अस्ति। अक्षय महोदय, स्वाध्यायात् मा, अनन्तरं मा इति मकारः आगच्छति, तर्हि मकारस्य स्थाने यत् न अस्ति सः सन्धि नियमेन अस्ति। जन्म अनन्तरम् एवम् अस्ति खलु? जन्म अधिकम् अनन्तरम्, उपनयन अधिकम् अनन्तरम्, जन्मानन्तरम्, उपनयनानन्तरं। सत्यम्। महोदय, आम्। नमो नमः। नमो नमः रमेश महोदय, स्वागतम। महोदय। आम, विरल महोदय, स्वागतम। हाँ महोदय, ये बुधवार को आपका और जयश्री मैम का दोनों का क्लास होता है, तो मतलब बुधवार का हमारा अलग को नहीं हो सकता? दोनों क्लास एक दिन में अटेंड करना